అని ప్రశ్నించే యువనరేంద్రుడిని శ్రీ రామకృష్ణ పరమహంస తన పవిత్ర స్పర్శతో ఎలా మేల్కొల్పారో మనం చూస్తాం. నరేంద్రుడిలోని సందేహాల చీకటిని తొలగించి ప్రపంచాన్ని ప్రభావితం చేసిన స్వామి వివేకానందగా మార్చిన ఆ పవిత్ర ప్రయాణమే ఈ నాటకానికి మకుటం. శ్రీ రామकृष्ण परमहंसः तस्य पवित्रेण मनसा युवनरेन्द्रस्य संशयान् कथं निवारितवान्, कथं च तं विवेकानन्दं संस्कृतवान् इति अत्र वयं द्रक्ष्यामः. एतत् वृत्तान्तम् आध्यात्मिक इतिहासस्य एकम् अद्भुतघटना अस्ति. कथं जिज्ञासोः नरेन्द्रस्य मनः करुणामयस्य गुरोः पादपद्मयोः दासोहम् अभवत् तदेव अत्र प्रदर्शितम्. प्रथमं दृश्यम्. स्थानं कोलकाता दक्षिणेश्वरम् 1881 तमे वर्षे दक्षिणेश्वरमन्दिरे एकस्मिन् लघुप्रकोष्ठे श्रीरामकृष्णः आसने उपविशति. तस्य मुखे दिव्यं मन्दहासं. तस्मिन्नेव समये व्याकुलमनसा नरेन्द्रः प्रविशति. महाशय, अहम् एतं प्रश्नं बहून् पण्डितान्, अर्चकान्, नेतॄन् च अपृच्छम्. कोऽपि मह्यं योग्यम् उत्तरं न दत्तवान्. अतः अहं भवन्तं पृच्छामि. किं भवान् ईश्वरं दृष्टवान्? आम्, यथा अहं त्वां पश्यामि तथैव अहम् ईश्वरं पश्यामि. इतोपि अत्यन्तं स्पष्टतया पश्यामि. देवः द्रष्टुं शक्यते, तेन सह सम्भाषणमपि शक्यते. यदि कश्चित् श्रद्धया ईश्वरार्थं रोदिति तर्हि सः निश्चयेन तं पश्यति. प्रथमवारं कश्चित् मनुष्यः स्वानुभवेन वदति यत् सः ईश्वरं दृष्टवान् इति. अत्र सन्देहास्पदं नास्ति. द्वितीय दृश्यम्. श्रीरामकृष्णः नरेन्द्रं स्पर्शां कर्तुं प्रयत्नं करोति. तिष्ठतु. नरेन्द्रः पृष्ठतः सरति. भवान् मां किं करोति? भवान् मां सम्मोहयितुं प्रयत्नं करोति. मम कुटुम्बः अस्ति, तस्य रक्षणं कर्तव्यं. मम भाविजीवनमपि अस्ति. किमर्थं भयं नरेन्द्र? अहं केवलं स्वर्णं शोधयामि. वत्स, त्वं मूलस्वर्णमसि. मया त्वं जगतः कृते सुन्दराभूषणरूपेण परिवर्तनीयः. अस्तु, सर्वं ससमयं भविष्यति. पञ्चवर्षाणि यावत् तयोः संवादः प्रचलति. नरेन्द्रः गुरोः प्रतिवाक्यं परिशीलयति. सः गुरोः दिव्यदर्शनानि भ्रमः इति चिन्तयति. सः अद्वैतभावम् अङ्गीकर्तुं निराकरोति. किं भवान् कथयति यत् एतत् पात्रमीश्वरः, एषः मार्जारः अपि ईश्वरः, किम् अहमपि ईश्वरः? एतत् सर्वं निरर्थकम्. एषः केवलं भवतः मनसि भ्रम. प्रतीक्षस्व नरेन्, अचिरादेव त्वम् एतत् सर्वं सत्यम् इति अङ्गीकरिष्यसि. जगदम्बा माम् उक्तवती, त्वं नरः सप्तऋषिमण्डलात् आगतः. त्वं मानवानां दुःखं निवारयितुम् अत्र आगतः. तृतीय दृश्यम्. यदा गुरुः रुग्णः सन् अन्तिमशय्यायां काशीपुरे आसीत्, तदा नरेन्द्रस्य मनसि पुनः सन्देहः उत्पन्नः. किम् एतादृश्यां वेदनायां स्थितः मनुष्यः ईश्वरः भवितुं शक्नोति? यदि सः इदानीं वदेत् तर्हि एव अहं विश्वसिमि इति. नरेन्द्रस्य मौनं विचारं ज्ञात्वा गुरुः मन्दस्वरेण वदति, यः रामः कृष्णः च आसीत् सः एव इदानीम् अस्मिन् शरीरे रामकृष्णः अस्ति.
अस्मिन् शुद्धनिशब्दे नरेन्द्रः अहङ्कारः विनष्टः। सः स्वस्य सर्वशक्तिं दत्तवान्, येन सः मानवादिं शिक्षयेत्। सर्वे संशयाः गताः। वेदान्तसिंहः अन्ततः जागृतः अभवत्। Merely to teach, they come to awaken. Such was Sri Ramakrishna. To some, a simple priest, to others, a God intoxicated saint. But in truth, he was an experience, a living harmony of all paths to the divine. गुरोः शक्तिः इदानीं जगतः शक्तिः अस्मि। आत्मानं दुर्बलं मा मन्यत्वम्। Do not call yourselves weak. यूयं सर्वे अमृतस्य पुत्राः. You are the children of immortal bliss. It was this very love and message of his master Sri Ramakrishna that Swamiji carried across the oceans. At the World Parliament of Religions in Chicago, when he addressed the gathering as Sisters and Brothers of America, it wasn't just a speech. It was the roar of his soul conquered the heart of the world. It was a roar of a soul that had realized God. In that moment, his purity and love conquered the heart of the world. Yet, Swamiji remained humble disciple. When asked to write a biography of his master, he wept and said, "Words are too small for that infinite light." Unable to bind the infinite with words, Swamiji chose music as his offering. From the depths of surrender rose the hymn, Khandana Bhava Bandhana. Each evening as it is sung in prayer, Aratrikam, it becomes bridge from the restless heart of humanity to the boundless compassion revealed through Sri Ramakrishna. Today these children showed us that purity is the ultimate power. It transformed a dacoit into a devotee and a skeptic into a world teacher. It is the eternal light that connects our past, our language, and our future. The love, purity, and grace of Sri Ramakrishna flow like a perennial river into every heart that calls him sincerely, that calls on him sincerely. So let us open our hearts to that living stream and cast the mold of our lives into the mold of our lives, into the mold of his life, that we too may awaken this love, purity, and light. Shunvantu Vishwe Amritastu Vishwe Amritasya putra Ahe Kamai Divyani Dastu Vedanenam Purusham Mahai
say together, arise. Arise, Awake, and stop not till the goal is reached. उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत. Arise, awake, and stop not till the goal is reached. मम नाम सानिका. अहं सप्तमकक्षायां पठामि. अस्मिन् नाटके अहं लक्ष्मी अस्मि. मम नाम नित्यसन्तोषिनी. अहं सप्तमकक्षायां पठामि. अस्मिन् नाटके शिवरामः अस्मि. मम नाम कमपाटी साहिती प्रज्ञा. अहं नवमकक्षायां पठामि. अस्मिन् नाटके अहं कथावाचिका अस्मि. मम नाम हविषा. अहं षष्ठकक्षायां पठामि. अस्मिन् नाटके चोरः अस्मि. मम नाम जयश्री. अहं षष्ठमकक्षायां पठामि. अस्मिन् नाटके अहं चोरस्य पत्नी अस्मि. मम नाम संहिता. अहं दशमकक्षायां पठामि. अस्मिन् नाटके अहं शारदा अस्मि. मम नाम तन्मयः. अहं नवमकक्षायां पठामि. अस्मिन् नाटके विवेकानन्दः अस्मि. मम नाम चन्द्रशेखरः. अहम् अष्टमकक्षायां पठामि. अस्मिन् नाटके अहं श्रीरामकृष्णः अस्मि. वयं विवेकानन्द बालविकासकेन्द्रस्य छात्राः स्मः. तत्र योगाध्ययनं, मूर्तित्रयस्य प्रेरणादायककथाः, वैदिकश्लोकाः, भजनानि अपि प्रतिरविवासरे पठामः. अस्मभ्यं संस्कृतं बहु रोचते. जयतु संस्कृतं, वदतु संस्कृतं, जयतु संस्कृतं, वदतु संस्कृतं. धन्यवादाः. जयतु श्रीरामकृष्ण, जयतु श्री शारदा माता, जय स्वामी विवेकानंद. ओम शांति शांति शांति. हरि ओम तत्सत्. श्री रामकृष्णार्पणमस्तु. Jai Ramakrishna. Thank you very much for this opportunity.